ॐ योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्याशिल्पनैपुणम्। ये केऽपि प्रश्नाः सन्ति चेत् प्रष्टुमर्हन्ति अवश्यम्। सन्ति वा प्रश्नाः? यदि न सन्ति तर्हि अग्रे गच्छामः। प्रायः न सन्ति वा इति आचार्य, अग्रे गच्छामः। पठन्ति वा केऽपि? अत्र नमस्कारः महोदय। नमस्कारः। दीर्घ नवीनं वार्तिकं किल अद्य? एवमेवम्, एकदेशिनः प्रयोजनान्तरवार्तिकम् इति। आम्। दीर्घप्लुतवचने च संवृतनिवृत्त्यर्थः। दीर्घप्लुतवचने च संवृतनिवृत्त्यर्थो विवृतोपदेशः कर्तव्यः। दीर्घप्लुतौ संवृतौ मा भूताम् इति। वृक्षाभ्यां देवदत्ता इति। इदानीं पश्यन्तु, ह्यः अस्माभिः किं चिन्तितम् इत्युक्ते विवृतोपदेशस्य प्रयोजनं चिन्तितमेकं। सत्यं खलु? तस्य वृतोपदेशात् अन्यत्रापि वृतोपदेशः श्रवणग्रहणार्थः इति अस्माभिः विचारः कृतः ह्यः। तर्हि इदानीं तद् सिद्धान्तिभिः किम् उक्तमासीत्? वृतोपदेशस्य प्रयोजनं दर्शितम् आसीत्। इदानीम् एकदेशी वैयाकरणः एव कश्चन इतोपि प्रयोजनान्तरमपि वर्तते इति प्रयोजनान्तरं साधयितुम् इदं वार्तिकम् आरभते। किमिति? दीर्घप्लुतवचने च संवृतनिवृत्त्यर्थः इति। इत्युक्ते कः वार्तिकस्य अर्थः इति चेत्, दीर्घः पुनश्च प्लुतः यत्र विधीयते तत्रापि दीर्घप्लुतयोः अपि संवृतत्वं प्राप्यते। अतः तस्य विवृतोपदेशार्थं किं कर्तव्यं? वार्तिकं वक्तव्यम् इत्याशयः। एकदेशी इदम् अस्माभिः सिद्धान्तभिः नाङ्गीक्रियते, यतः तस्य अग्रे पुनः निराकरणं क्रियते। परन्तु एकदेशी इदं वदति, विवृतत्वविधाने प्रयोजनान्तरमपि वर्तते इति सः प्रयोजनान्तरं साधयति। तत् किं प्रयोजनम् इति चेत् इदमेव। दीर्घप्लुतवचने दीर्घस्य वचनं दीर्घवचनं, तत्र कथं समासः? दीर्घवचनं पुनश्च प्लुतवचनम् इत्यत्र दीर्घस्य वचनं दीर्घवचनम्, एवमेव प्लुतस्य वचनं प्लुतवचनम्, अर्थात् दीर्घप्लुतविधायकं सूत्रम् इत्यर्थः। सम्यक् वा? दीर्घः येन सूत्रेण विधीयते तत्, प्लुतः येन सूत्रेण विधीयते तत् इत्यर्थः। तर्हि इदानीम् एकः अकारः वर्तते, सः संवृतः अस्ति। सम्यक् वा? संवृतः अकारः अस्ति इति कृत्वा तस्य स्थाने आदिश्यमानः यः दीर्घः आकारः, सः अपि स्थानिनः संवृतत्वात् आदिश्यमानः आदेशः अपि संवृतः एव आदिश्यते। सम्यक् वा? एवमेव यः प्लुतः आदिश्यमानः सः अपि स्थानिनः संवृतत्वात् संवृतः एव स्यात्। एवं खलु? आम्। तर्हि तस्य निवृत्त्यर्थं किं कर्तव्यं? विवृतोपदेशः कर्तव्यः इत्यर्थः। यथा इदानीं वृक्षाभ्याम् इति एकं रूपमस्ति। वृक्षाभ्याम् इति स्थिते किं भवति तत्र कार्यं? वृक्षाभ्याम् इति स्थिते वृक्षयोगभ्यां किं सूत्रं प्रवर्तते तत्र? बहुवचने झल्लेत् न, भ्याम् अस्ति खलु? आं सुपि च आचार्य। एवमेवं सुपि च। सुपि च इत्यनेन सूत्रेण दीर्घः प्रवर्तते। सम्यक् वा? वृक्षाभ्याम् इति रूपं सिद्ध्यति तदा।
तर्हि अत्र इदानीं यः विधीयमानः दीर्घः आकारः सः संवृतः एव स्यात्, सत्यं वा? अतः तन्मा भूत् इत्येतदर्थं किं कर्तव्यं? विवृतोपदेशः कर्तव्यः। तदा तु विवृतः अकारः वर्तते इति कृत्वा स्थानिनः अकारस्य विवृतत्वात् आदिश्यमानः यः आकारः सः अपि विवृतः एव आदिश्यते। एवमेव तत्र प्लुतविषये अपि देवदत्ता इति अस्ति उदाहरणम्। केन सूत्रेण तत्र प्लुतः विधीयते? देवदत्ता इति अस्ति उदाहरणं। प्लुतः तत्र विधीयमानः गुरोर्नृत्य वा आचार्य? सम्यक् न जानामि अहं सूत्रं। इतोपि एकं सूत्रं न अत्र तेन न आह्वानं तेन न वा? क्रियमाणमस्ति। इदानीम् अहं कमपि आह्वयन्ती अस्मि, देवदत्त इति नामकः एकः वर्तते, तं मया इदानीम् अहं तम् आह्वयन्ती अस्मि। सम्बुद्ध्य कश्चित् सूत्रमस्ति वा? दूराद्धूते च इति एकं सूत्रम् आम्, दूराद्धूते च, आमाम्। सम्यक् वा? तेन सूत्रेण अत्र प्लुतः विधीयमानः अस्ति। यदि स्थानी अकारः विवृतः न स्यात्, संवृतः स्यात्, तर्हि तस्य स्थाने आदिश्यमानः यः प्लुतः वर्तते सः अपि संवृतः एव स्यात्। सम्यक् वा? अतः किं कर्तव्यं? यः अकारः तस्य विवृतत्वं वक्तव्यं। तदा तु स्थानिनः विवृतत्वात् आदिश्यमानौ यौ दीर्घप्लुतौ तौ अपि विवृतावेव आदिश्यते। एतावत् स्पष्टम्? एतदर्थं वार्तिकम् अपेक्षितम् इति एकदेशिनः आशयः। पश्यन्तु, एकवारं पङ्क्तिं पठामि, यदि समन्वयः न भवति चेत् प्रष्टुं शक्यते। दीर्घप्लुतवचने च संवृतनिवृत्त्यर्थः किं कर्तव्यम्? अकारस्य वृतोपदेशः कर्तव्यः इत्याशयः। दीर्घप्लुतवचने च संवृतनिवृत्त्यर्थः विवृतोपदेशः कर्तव्यः। दीर्घप्लुतौ संवृतौ मा भूतामिति वृक्षाभ्यां देवदत्ता इति। स्पष्टमे तावत्? आम्। सर्वेभ्यः अपि स्पष्टम् इति भावयामि। अग्रे प्रतिपं पठन्ति वा? विवृतत्वप्रतिज्ञाने प्रयोजनान्तरमाह दीर्घेति। अस्ति विवृतत्वप्रतिज्ञाने संवृतस्य अकारस्य स्थाने संवृतयोरेव दीर्घप्लुतयोः प्रसङ्गः इत्यर्थः। इदानीं तदेव पुनः तत्र प्रतिपकारोऽपि वदति, विवृतत्वप्रतिज्ञाने प्रयोजनान्तरमाह इत्युक्ते यद् विवृतत्वम् अकारस्य उक्तं तत्र अन्यदपि प्रयोजनं वर्तते इति प्रयोजनं ज्ञापयितुं वार्तिकान्तरं वदति। किं तत् इति चेत् दीर्घप्लुतवचने च संवृतनिवृत्त्यर्थः इति। यदि अकारः विवृतः न स्यात्, संवृतः एव यदि अकारः स्यात्, तर्हि तस्य अकारस्य संवृतत्वे संवृतस्य अकारस्य स्थाने आदिश्यमानौ यौ दीर्घौ क्षम्यतां यौ दीर्घप्लुतौ तौ अपि सावर्ण्यात् किं संवृतावेव आदिश्येताम्। अतः तन्मा भूत् इति कृत्वा किं कर्तव्यम्? अकारस्य विवृतत्वं वक्तव्यम् इत्यर्थः। तदेव लिखति, असति विवृतत्वप्रतिज्ञाने। यदि अकारस्य विवृतत्वं न प्रतिज्ञायते तर्हि इत्यर्थः। असति विवृतत्वप्रतिज्ञाने संवृतस्य अकारस्य स्थाने सावर्ण्यात् संवृतयोः एव दीर्घप्लुतयोः प्रसङ्गः इत्यर्थः। तदर्थं किं कर्तव्यम्? अकारस्य विवृतत्वं वक्तव्यम् इति एकदेशिनः आशयः। स्पष्टं वा एतावत्? आम्। तत्र पश्यन्तु, अधः एका छाया इति टीका अस्ति, तत्र अष्टमबिन्दुः वर्तते एकम्। आचार्य किञ्चित् उपरि कुर्वन्ति वा? इतोपि किञ्चित्। तत्र पश्यन्तु, छायायाम् अष्टमबिन्दुः अस्ति एकम्। ह्रस्वस्य दीर्घप्लुतविधौ इत्यर्थः। दृश्यते खलु? अन्ते अस्ति तत्र ह्रस्वस्य, यत्र इदानीं दीर्घः वा प्लुतः वा यत्र विधीयते तत्र
संवृतस्य प्राप्तिः भविष्यति तदर्थं किं कर्तव्यमस्ति अकारस्य विवृतोपदेशः कर्तव्यः इत्याशयः तत्र सरलतया छायाटीकायां दत्तमस्ति अहम् एकवारं पङ्क्तिं पठामि ह्रस्वस्य दीर्घप्लुतविधौ इत्यर्थः दीर्घप्लुतौ स्थानिनः अकारस्य संवृततया संवृतावेव स्यातामिति तौ मा भूताम् इति धात्वादिस्थस्य अकारस्य विवृतोपदेशः कार्यः इत्यर्थः स्पष्टं वा तदेव इदानीं यत् चिन्तितं सः एव विषयः तत्र तैः बहु सरलतया लिखितः अस्ति धात्वादिषु विद्यमानस्य अकारस्य विवृतत्वम् एतदर्थमपि वक्तव्यम् इति एकदेशिनः आशयः एतदर्थम् इत्युक्ते यत्र ह्रस्वस्य स्थाने दीर्घप्लुतयोः विधानं तत्र दीर्घप्लुतयोः विवृतत्वं भवतु इति धिया अकारस्य विवृतत्वं वक्तव्यम् इत्याशयः स्पष्टं वा एतावत् आमाचार्य अग्रे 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 पठन्ति वा तर्हि एवम् इदानीं ते आक्षेपः न एकदेशिना एवं प्रयोजनान्तरम् उक्तं तदा सिद्धान्तिभिः समाधानं दीयते इदानीं नास्ति इदं प्रयोजनं भवितुं नार्हति इति यद् एकदेशिनः प्रयोजनं तस्य निराकरणं कुर्वन्ति इतः परम् हा पङ्क्तिं पठन्ति वा नैव लोके न च वेदे दीर्घप्लुतौ संवृतौ स्तः कौ तर्हि विवृतौ यौ स्तः तौ भविष्यतः सिद्धान्तिभिः उच्यते इदानीं भवता तैः किमुक्तं यः ह्रस्वः आकारः संवृतः तस्य स्थाने आदिश्यमानौ दीर्घप्लुतावपि संवृतौ स्यातामिति खलु यदि दीर्घस्य पुनश्च प्लुतस्य संवृतत्वम् अस्ति तर्हि खलु तस्य आदेशः दीर्घः वा प्लुतः वा संवृतः कुत्रापि नास्ति एव लोकेऽपि नास्ति वेदेऽपि नास्ति तर्हि यद्यपि अकारः संवृतः तथापि तस्य स्थाने आदिश्यमानौ यौ दीर्घप्लुतौ तौ तु विवृतावेव अवश्यं भवतः किमर्थम् इत्युक्ते संवृतौ तावद् नैव स्तः इति कृत्वा तर्हि कौ स्तः इत्युक्ते विवृतावेव स्तः तयोः एव आदेशः भविष्यति अतः स्पष्टं वा तदेव तत्र वदति नैव लोके न च वेदे दीर्घप्लुतौ संवृतौ स्तः दीर्घप्लुतौ संवृतौ लोके वा वेदे वा कुत्रापि न स्तः इत्यर्थः तर्हि कौ स्तः इति चेत् विवृतावेव स्तः तर्हि यौ स्तः तयोः एव आदेशः भविष्यति तस्मात् भवद्भिः यदिदानीम् उच्यमानं प्रयोजनान्तरं तद् भवितुं नार्हति इति अस्माभिः सिद्धान्तिभिः निराकरणं क्रियते तस्य अवगतम् अवगतम् हा अग्रे प्रदीपं पठन्ति वा नैव लोके इति असत्यपि सावर्ण्ये लिङ्गादकारस्य संवृतस्य विवृतौ दीर्घप्लुतौ भविष्यतः यदयम् अतो दीर्घो यनि अतो रोरप्लुतादप्लुते इत्याह इति भावः इदानीं पश्यन्तु अकारः यः स्थानी सः संवृतः वर्तते आदिश्यमानः यः दीर्घः उत प्लुतः सः तु विवृतः आदिशति इति खलु तर्हि इदानीं तयोः सावर्ण्यं भवति सिद्ध्यति वा न खलु किमर्थं न सिद्ध्यति खलु यतः तयोः प्रयत्नभेदः अस्ति एकः संवृतः एकः विवृतः अस्ति आदिश्यमानौ तावत् विवृतौ स्तः तर्हि इदानीं तयोः सावर्ण्यं न चेत् कथं तत्र आदेशः भवितुमर्हति इदानीं दीर्घप्लुतयोः सावर्ण्याभावात् आदेशः न स्यात् खलु प्रश्नः अवगतः वा न अवगम्यते मया नावगतं वा पुनरेकवारं प्रश्नः पश्यन्तु इदानीं यः ह्रस्वः आकारः वर्तते किं तत्र उदाहरणमस्माभिः दृष्टं वृक्ष इति अस्ति तत्र यः अकारः तस्य कः प्रयत्नः अस्ति तस्य संवृतः
संवृतः प्रयत्नः अस्ति तस्य स्थाने आम्। आदिश्यते यः दीर्घः आकारः तस्य कः प्रयत्नः विवृतः विवृतः। स्थान विवृतः सावर्ण्यं एवं नास्ति। तर्हि तयोः सावर्ण्यं न सिद्ध्यति खलु इदानीं आम्। अकारस्य सवर्णः आकारः न चेत् कथं सः अकारस्य स्थाने आदिश्येत आम्, तर्हि विवृतोपदेशः कर्तव्यः। आदेशः न स्यात् खलु इति चेत् आम्। नास्ति तत्र आदेशः भवितुमर्हति तदेकेन सूत्रेण ज्ञाप्यते आम्। यद्यपि अकारः संवृतः आकारः विवृतः तथापि अकारस्य स्थाने आकारस्य आदेशः भवति इति अतो दीर्घो यङि इति एकं सूत्रमस्ति किमुच्यते तेन आम्। सूत्रेण इति अर्थः वक्तुं शक्यते वा अकारात् परे आम् यदि महोदय, यै अकारस्य प्रत्याहारे अनुस्वारस्य परे यदि यै वर्ण सन्ति चेत् तर्हि परसवर्णः आदेशः भवति। अकारात् परे अनुस्वारात् न अकारात् परे अतो दीर्घो दीर्घः यै अनुस्वारस्य विधीयते आम् तेन अकारात् सूत्रेण परे न अनुस्वारस्य यै वर्णे परे परसवर्णादेशः भवति। न न न न दीर्घविधानं अतो करोति इदं सूत्रम् अकारात् परे वदामि। यदि कोऽपि यै प्रत्याहारेषु अन्यतमः वर्णः अस्ति चेत् पूर्वपरयोः स्थाने तत्र दीर्घादेशः भवति। न न न न यदि यञादि सुप्रत्ययः यदि परे अस्ति यः सुप्रत्ययः सः यदि यञादि यञ् इति प्रत्याहारः तत् प्रत्याहारस्थाः केऽपि वर्णाः यदि तत्र भवन्ति प्रत्ययेषु तर्हि यञादौ सुपि प्रत्यये परे अतः अङ्गस्य अदन्तं यदङ्गं तस्य आम्, आम्। दीर्घः विधीयते स्मृतं यथा पठामि पठामः। एवं स्पष्टं वा आम् स्पष्टं। पश्यन्तु आचार्य इदानीं किमपि प्रष्टुमागतं वा श्रूयमाणं खलु मम ध्वनिः न श्रूयमाणं खलु न न आम्, आम्, आचार्य आम्। स्पष्टमिति उक्तवती। अस्तु अस्तु तर्हि पश्यन्तु इदानीं यदि स्थानिनः अकारस्य संवृतत्वात् तस्य स्थाने दीर्घस्य आदेशः यदि न स्यात् तर्हि अनेन इदं सूत्रं किमर्थं वक्तव्यम् अतः इत्यत्र अकारः तु संवृतः अस्ति आदिश्यमानः आकारः दीर्घः अस्ति तर्हि संवृतस्य अकारस्य स्थाने दीर्घः इदानीं दीर्घस्य आकारस्य विधानं क्रियमाणमस्ति अतो दीर्घो यङि इत्यनेन सूत्रेण तर्हि तद् व्यर्थं स्यात् एवं खलु व्यर्थं सत् किं ज्ञापयति इत्युक्ते यद्यपि अकारः संवृतः तथापि तस्य स्थाने अवश्यं विवृतस्य आकारस्य आदेशः भवितुमर्हति इति ज्ञापयति स्पष्टं तदेव तत्र इतोपि एकं सूत्रमपि ज्ञापकम् उच्यते तत्र अतोरोरप्लुतादप्लुते इति एकं सूत्रमस्ति श्रुतमिदम् उत्वं विधीयते अनेन सूत्रेण उत्वम् अत्र ह्रस्वाकारात् परे यदि उत्वम् अस्ति चेत् तस्य रेफः यदि रेफः अस्ति चेत् रेफस्य स्थाने उत्वम् एवं ह्रस्वाकारात् परे यदि रेफः अस्ति ह्रस्वाकारात् परे यदि रेफः अस्ति तर्हि तस्य रेफस्य उत्वं विधीयते कदा इत्युक्ते ह्रस्व अकारे परे एवम् अर्थः अस्ति अस्य अस्तु वा अत्र पश्यन्तु अप्लुते अतिपरे इति उच्यते तत्र अप्लुतात् अतः परस्य रोः उत्वं विधीयते कदा इत्युक्ते अप्लुते अतिपरे तर्हि अप्लुते अतिपरे इत्यस्य कः अर्थः इत्युक्ते प्लुतभिन्ने इत्यर्थः अप्लुतः इत्युक्ते प्लुतः न एवं खलु तर्हि प्लुतभिन्ने अकारे परे एव रोः उत्वं विधीयते यदि अकारस्य प्लुतः यदि नैव स्यात् तर्हि पुनः कुतः तत्र अप्लुते इति दलग्रहणं कर्तव्यं सूत्रे गृह्यमाणं वा आं भगिनि आमाचार्य एवं खलु न कर्तव्यमासीत् तथापि अप्लुते इति दलग्रहणं कृतम् इति कृत्वा तद् ज्ञायते किमिति ज्ञापयति यद्यपि अकारः
संवृतः वर्तते तथापि तस्य प्लुतः तु आदेष्टुं शक्नोति, प्लुतस्य आदेशः तु तत्र भवितुमर्हति इति ज्ञापयति। स्पष्टं? पङ्क्तिं पठामि एकवारं। नैव लोके इति असत्यपि सावर्ण्ये लिङ्गात्, लिङ्गात् इत्युक्ते ज्ञापकात् इत्यर्थः। तत् किं ज्ञापकम् इति चेत् सूत्रमेव ज्ञापकम्। लिङ्गात् अकारस्य संवृतस्य विवृतौ दीर्घप्लुतौ भविष्यतः यदयम् अतो दीर्घो यञि अतो रोरप्लुतादप्लुते इत्याह इति भावः। एताभ्यां सूत्राभ्यां दीर्घस्य पुनश्च प्लुतस्य तत्र विधानं भवितुमर्हति इति ज्ञाप्यमानमस्ति। एतावत् स्पष्टं खलु? स्पष्टम्। एतावत् भवतु। अग्रिमं श्वः अनुवर्तयामः। अस्तु। हम्म। ह्यस्तनवर्गस्य ध्वनिमुद्रणमपि अपेक्षितं महोदये। हा, आचार्य। हरि ओम् मातृश्री। समापयामः आचार्य। समापयामः। अस्तु। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्याज्ञाशिल्पनैपुणम्। धन्यवादाः।